समबाहुर्युधिष्ठिरा नैनं पठते नित्यं शूद्रात् पापात् प्रमुच्यते गर्भिणी जनयेत् पुत्रां कन्या भर्तारम् आप्नुयात् सर्वमेति तनोकृशाः रासमुष्टिं मया दत्तं सुरभिप्रतिगृह्यताम् फलानां कोशहस्रस्य प्रपद्या ब्रह्मणा पुरा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो धरा ओम सुरभि वैष्णवी माता नित्यं विष्णुपदे स्थिता भोगासं तु मया दत्तं सुरभि प्रतिगृह्यताम् गावो मे मातरः सर्वमेव तनो कृशाः कामदोर्ते स्वयं कामादि पापात् प्रमुच्यते गर्भिणी जनयेत् पुत्रां कन्या भर्तारम् आप्नुयात् सायं प्रातस्तु पठतां शान्तिर्स्वस्य यनं